लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमा दधती भारती कवेर्जयति। काव्य प्रकाश ग्रंथस्य दशमे उल्लासे अर्थालंकाराः विचारिताः सन्ति। अर्थालंकाराणाम् उपरि एतावत् कालं यावत् विचारः प्राचलत्। अद्य अन्तिमः अवशिष्टः अलंकारः वर्तते शंकरः। शंकरस्य विषये काव्य प्रकाशे किम अभिहितम् इति निष्कर्ष रूपेण अद्य प्रतिपाद्यते। एवं काव्य प्रकाश निरूपितार्थालंकार विषयकस्य विचारस्य पूर्णता अद्य भवति। पूर्वस्मिन् दिने संसृष्टेः विषये व्यचारि अद्य क्रमः वर्तते शंकरस्य पूर्वमेव प्रतिपादितम् यत् नीरक्षीरन्यायेन अलंकाराणां मिश्रणं शंकरः उच्यते। एष शंकरः त्रिविधः भवति। क्वचित् अलंकाराः परस्परम् अंगांगी भावेन संबद्धा भवन्ति। कश्चित् अलंकारः कंचन अन्यम् अलंकारम् उपकरोति। एवं उपकृतः अन्यः अलंकारः तम उपकारकम् अपि उपकरोति। यत्र अलंकारेषु अंगतायाः अंगितायाश्च परस्पर विवक्षा भवति तत्र अंगांगी भावनामकः शंकरः उच्यते। अस्यैव अपरम नाम वर्तते अनुग्राह्यानुग्राहक भावः। अनुग्राह्यम् अंगी भवति, प्रधानं भवति, अनुग्राहकम् अंगं भवति। एवं अनुग्राह्यानुग्राहक भावरूपः अंगांगी भावरूपः वा शंकरः प्रथमः वर्तते। द्वितीयः शंकरः तत्र भवति यत्र द्वयोः बहूनां वा अलंकाराणां समवाये सति कः अलंकारः ग्राह्यः इति निश्चयेन वक्तुं न शक्यते। उपमा ग्राह्या अथवा रूपकं ग्राह्यम्। एकस्य अलंकारस्य निश्चयः यत्र न भवति, एकस्य अलंकारस्य साधकं प्रमाणं बाधकं वा प्रमाणं यत्र न भवति तत्र संदेह शंकरः मन्यते। तृतीयः शंकरः वर्तते यत्र शब्दार्थालंकारयोः एकस्मिन्नेव पदे
प्रवेशः भवति। एष शङ्करः एकाश्रय शङ्करः उच्यते। एवं शङ्करस्य त्रयः भेदाः। अंगांगी भावः शङ्करः, संदेह शङ्करः, एकाश्रय शङ्करश्च। तत्र अनेकानि उदाहरणानि काव्यप्रकाशे प्रदर्शितानि। तत्र एकैकम् उदाहरणम् अत्र प्रस्तूयते। तत्र अंगांगी भाव शङ्करस्य विषये उक्तम् अविश्रान्तिजुषाम् आत्मनि अंगांगित्वं तु शङ्करः। अंगांगित्वम् अंगांगी भावः केषाम् अलङ्काराणाम्, कीदृशाम् अलङ्काराणाम् तो अविश्रान्तिजुषाम्। ये अलङ्काराः आत्मनि विश्रान्ताः न भवन्ति, ये अलङ्काराः अन्यम् अलङ्कारम् उपकर्तुं प्रवर्तन्ते, न तो आत्मनि एव विश्रान्ताः भवन्ति। अत्र एकस्मिन्नेव अलङ्कारे चमत्कारजनकत्वं न भवति, अपितु द्वयोः त्रयाणां वा अलङ्काराणां यः अंगांगी भावः स एव चमत्कृतिजनकः भवति। अतः अलङ्काराणाम् अत्र आत्मनि अविश्रान्तिः उक्ता। एते एव यत्र आत्मनि अनासादित स्वतंत्र भावाः। अलङ्काराः यदि स्वरूपे स्वातन्त्र्येण विश्रान्ताः न भवन्ति, अपितु परस्परं प्रति उपकर्तुं प्रवर्तन्ते, तो अनासादित स्वतंत्र भावाः अलङ्काराः परस्परम् अनुग्राह्यानुग्राहकतां दधति धारयन्ति। स एषां संकीर्यमानत्वात् संकीर्यमानरूपत्वात् शङ्करः उच्यते। अत्र अलङ्कारः स्वात्मनि स्वतंत्र रूपेण विश्रान्तः न भवति। चमत्कृति जनकता स्वात्मनि स्वातन्त्र्येण न भवति, अपितु परस्परोपकार करणे एव चमत्कृति जनकता जायते भवति। तत्र उदाहरणद्वयं प्रस्तुतम्। एकम् उदाहरणं यत्र प्रदर्श्यते, श्लोकः वर्तते आत्ते सीमन्तरत्ने मरकतिनिहते मरकतिनिहृते हेमताटङ्कपत्रे लुप्तायां मेखलायां झटिति मणितुला कोटियुग्मे गृहीते शोणं बिम्बोष्ठकान्त्या त्वदरिमृगदृशां यित्वरीणाम् अरण्ये राजन् गुञ्जाफलानां सृजयति शबरा नैव हारं हरन्ति। अत्र कश्चित् राजानं स्तौति। स वदति कविः, हे राजन्, तव ये शत्रवः सन्ति, ते शत्रवः
रणे त्वया हताः तेषां शत्रूणाम् अनाथाः याः स्त्रियः सन्ति ताः त्वद्भयेन वनं पलायिताः। एवं वने निरन्तरं ताः त्वद्भयात् भ्रमन्ति। ताः शत्रूणां स्त्रियः अलङ्कृताः सन्ति। इतस्ततस्ताः भ्रमन्ति तत्र दस्यवः शबराः ये सन्ति। शबर जाति विशेषाः याः जनजातयः सन्ति ताः तासाम् अलङ्कारान् आभूषणानि लुण्ठन्ति गृह्णन्ति बलात् हरन्ति। तत्र शबराः किं कुर्वन्ति पूर्वं सीमन्तरत्नं हरन्ति। सीमन्ते वर्तमानं यत् वर्तते रत्नं चूड़ामणिः यः वर्तते तत् सीमन्तरत्नं हरन्ति। तो उक्तम आत्ते सीमन्तरत्ने सीमन्तरत्ने गृहीते सति पुनः सीमन्तरत्नं हृत्वा ते तासां कर्णयोः ताटङ्कनामकं यत् आभूषणं वर्तते यत् मरकत मणियुक्तं वर्तते तत् आभूषणं ते शबरा हरन्ति। तो मरकतिनी मरकतयुते हेमताटङ्कपत्रे हेम्नः स्वर्णस्य ताटङ्कपत्रे ताटङ्कनामके कर्णाभूषण विशेषे हृते सति एवं कर्णाभूषणं हरन्ति। पुनः स्त्रीणां कटिप्रदेशे मेखला वर्तते रशना अस्ति। तो मेखला या वर्तते सा शबरैः छिद्यते छुरिकादिभिः छिद्यते। एवं मेखलायां लुप्तायां मेखला यदा लुप्ता भवति छिन्ना भवति गृहीता भवति तदनन्तरं ते शबराः चरणेषु वर्तमानं नूपुरनामकं भूषणं हरन्ति। तो झटिति मणितुला कोटि युग्मे गृहीते झटिति शीघ्रं मणितुला कोट्योः युग्मे। मणितुला कोटिः नाम रत्नघटितं पादकटकं पादाभूषणं रत्नघटितं यत् वर्तते तद युग्मे नूपुरद्वये इति यावत् हृते। एवं शबराः पूर्वं सीमन्तरत्नं हरन्ति ततः मरकतमणि भासुरं हेमताटङ्कपत्रं हरन्ति ततः मेखलां हरन्ति तदनन्तरं चरणगतं नूपुरद्वयं गृह्णन्ति। पुनः ते शबराः हारं हर्तुम् इच्छन्ति
किंतु हारः यः वर्तते कंठात् वक्षस्थले लम्बमानः यः हारः, हार शब्दस्य अर्थः मुक्ताहारः। मुक्तारूप पद प्रयोगाभावेपि हार शब्दः मौक्तिकहारस्यैव बोधकः भवति। तर्हि हारान्ते सबराः नैव हरन्ति, यतो हि मौक्तिकहारोपरि तासां नायिकानाम् ओष्ठस्य या वर्तते रक्तवर्णा कान्तिः, सा कान्तिः हारेषु पतति, येन हाराः रक्तवर्णाः दृश्यन्ते। अतः तत्र सबराणां हारेषु भ्रमः भवति यत् मौक्तिकहाराः एते न सन्ति, अपितु गुञ्जायाः हाराः सन्ति। गुञ्जा मूंगा इति उच्यते। तो गुञ्जाफलानां स्रजं मत्वा हारान् न हरन्ति इति यत्र वर्णितं वर्तते। तो सीमन्तरत्ने आत्ते गृहीते मरकतिनी हेमताटंकपत्रे च हृते एवं मेखलायां झटिति लुप्तायां छिन्नायां मणितुला कोटियुग्मे गृहीते सति शबराः हे राजन् त्वदरि मृगदृशां तव अरीणां याः मृगदृशः सन्ति मृगनयनाः याः रमण्यः सन्ति याः इत्वर्यः सन्ति गमनं यात्रा येषां स्वभावः जातः वर्तते इत्वर्यः या सन्ति येन न सजी सरतिभ्यः क्वरपीति येन धातोः यत्र क्वरप् प्रत्ययः ताच्छिल्ये विहितः यासां स्त्रीणां गमनम् इदानीं स्वभावः जातः वर्तते। तत्त्वदरि मृगदृशाम् इत्वरीणाम् अरण्ये वने इत्वरीणां गमनस्वभावानां त्वदरि मृगदृशाम् बिंबोष्ठकान्त्या बिंबफल सदृशः यः ओष्ठः तस्य कान्त्या शोणं रक्तवर्णं हारं सबराः न एव हरन्ति, यतो हि गुञ्जाफलानां स्रजः इति बुद्धिः तेषु भवति। तो गुञ्जाफलानि यानि सन्ति तेषां तथा मूल्यं नास्ति, तुच्छं वर्तते इति कृत्वा हारं न हरन्ति। अत्र स्त्रीणाम् ओष्ठकान्त्या ओष्ठस्य रक्तिम्ना हारस्य यः श्वेतवर्णः वर्तते स अत्र तिरोहितः। ओष्ठस्य रक्तगुणः रक्तगुणेन अभिभूतः जातः हारनिष्ठः शुभ्रगुणः श्वेतगुणः, अतएव हारः रक्तवर्णः प्रतीयते। तस्मात् हारेषु गुञ्जाफलस्य बुद्धिः भवति। एवं अत्र द्वौ अलङ्कारौ स्तः। एकः अलङ्कारः वर्तते तद्गुणः अलङ्कारः, यस्य विषये पूर्वं चर्चा कृता। तस्य गुणः
पदार्थस्य गुणः अत्र पदार्थान्तरे आगच्छति। तो ओष्ठगतः यः वर्तते शोणगुणः, तस्य शोणगुणस्य संक्रांतिः हारे वर्तते। शोणगुणेन श्वेतगुणः अभिभूतः। यदि शोणगुणेन अभिभूतः श्वेतगुणः न भवेत्, तदा हारेषु गुंजाफलस्य भ्रान्तिः न स्यात्, सबरगता भ्रान्तिः न स्यात्। एवं तद्गुणालंकारः अत्र भ्रान्तिमतः अलंकारस्य उपकारकः वर्तते। तदेव उच्यते अत्र तद्गुणम् अपेक्ष्य भ्रान्तिमता प्रादुर्भूतम्। अत्र तद्गुणालंकारः अंगम वर्तते, अंगी वर्तते। भ्रांतिमान अलंकारः अत्र अंगी वर्तते। तो तद्गुणम् अपेक्ष्य भ्रांतिमता प्रादुर्भूतम्। एवं भ्रांतिमतः आश्रयेण अत्र यः वर्तते तद्गुणः प्रवर्तते। एवं सचेतसां सहृदयानां प्रभूत चमत्कृति निमित्तं वर्तते। तद्गुणस्य भ्रांतिमतश्च अंगांगी भाव रूपः संकरः अत्र चमत्कारी वर्तते। बिंबोष्ठ कांत्या सोनम इत्यत्र यः तद्गुणः अलंकारः सः गुंजाफलानां स्रजः इमे हाराः सन्ति इति भ्रांतिमन्तम् अलंकारम् भ्रांतिमतः अलंकारस्य स्वरूपं निष्पादयति, अनुगृह्णाति। एवं तद्गुणस्य भ्रांति जनकत्वेन भ्रांतिमत साहाय्येन चारुत्वस्य अतिशयः अत्र वर्तते। यदि तद्गुणः न भवेत् तर्हि भ्रांतिमान् न अत्र निष्पद्येत, भ्रमः एव न स्यात्। एवं अंगांगी भावः संकरः अत्र दर्शितः। एवं अन्यदपि उदाहरणं तत्र प्रदर्शितं। जटा भाभिः करधृतकलंकाक्षबलयः वियोगी व्यापत्ते रिवकलितवैराग्य विशदः परिप्रेङ्खत्तारा परिकर कपालांकित तले शशि भस्मा पाण्डुः पितृवन इव व्योम्नि चरति। अस्य श्लोकस्य अर्थः अत्र अलंकाराणाम् अंगांगी भावः यः वर्तते स मूले प्रतिपादितः अस्ति। अत्र उपमा रूपकम् उत्प्रेक्षा श्लेषश्च एते चत्वारः अलंकाराः ये सन्ति तेषाम् अंगांगी भावः सम्बन्धः। अंगांगी भावः यत्र संकरः वर्तते, अतएव अत्र
शंकरस्यैव चमत्कृति जनकत्वम् अस्ति एवं अंगांगी भाव रूपः शंकरः एकः भवति। यथा अर्थालंकारयोः अंगांगी भाव रूपः शंकरः भवति तथा शब्दालंकारयोः अपि शंकरः भवति। एतदपि काव्य प्रकाशे उदाहृतम् कि राजति तटीयमभिहत दानव रासातिपाति सारावनदा गजता च जूथ मविरत दान वरा सातिपाति सारावनदा। अत्र पद्ये यमकालंकारस्य एवं अनुलोम प्रतिलोम नामकस्य चित्रालंकारस्य वर्तते। अंगांगी भावः शंकरः एवं शब्दालंकारयोः अपि शंकरः भवति। अर्थालंकारयोः अर्थालंकाराणां वापि शंकरः भवति इति काव्य प्रकाशे उदाहृतं वर्तते। एवं अंगांगी भावः शंकरः प्रथमः वर्तते। पुनः द्वितीयः वर्तते संदेह शंकरः। यत्र अनेके अलंकाराः भवन्ति तत्र एकस्य ग्रहे अन्यस्य च परित्यागे साधकं बाधकं वा किमपि प्रमाणं नावतरति तदा संदेह शंकरः भवति। एतदेव उच्यते एकस्य च ग्रहे न्यायदोषाभावात् अनिश्चयः। अनिश्चयः नाम संदेहः। तो न्यायस्य न्याय शब्देन यत्र साधक प्रमाणं विवक्षितं दोष शब्देन कस्यचित् अलंकारस्य बाधकं प्रमाणं विवक्षितं। तो न्यायस्य साधक प्रमाणस्य दोषस्य बाधक प्रमाणस्य च यत्र अभावः भवति तत् एकस्य ग्रहे एकस्य निश्चये साधक बाधकाभावात् यः संदेहः जायते स संदेह शंकरः। तदेव उक्तं द्वयोः बहूनां वा अलंकाराणाम् एकत्र समावेशेपि विरोधात् न यत्र युगपदवस्थानं न च एकतरस्य परिग्रहे साधकं तदितरस्य वा परिहारे बाधकम् अस्ति। येन एकतरः एव परिगृह्येत स निश्चयाभावरूपः द्वितीयः शंकरः वर्तते। अत्र समुच्चयेन शंकरस्यैव आक्षेपात् कि तेषां अलंकाराणां शंकरः एव यत्र प्रतीयते। उदाहरणम् एकं दत्तं वर्तते। तत्र प्राकृतगाथा एका अस्ति। यथा जह गहिरो इति। अत्र संस्कृत छाया वर्तते। यथा गभीरः यथा रत्न निर्भरः यथा च निर्मलच्छायः तथा किं विधिना एष सरसपानीयः जलनिधिः न कृतः। कश्चित् कथयति अयं
जलनिधिः समुद्रः गभीरः वर्तते अस्य अन्तः ज्ञातुं न शक्यते कियत् गाम्भीर्यम् अस्य वर्तते तो गभीरः वर्तते। एवं रत्नाकरः अयम् अस्ति रत्नानां निर्भरः निःशेषेण धारकः वर्तते रत्नाकरः वर्तते यत्र रत्नानि अपि सन्ति। एवं अस्य समुद्रस्य छाया कान्तिः सौन्दर्यम् अपि निर्मलं वर्तते निर्मलच्छायः अयं वर्तते निर्मला छाया अस्य अस्ति तो निर्मलच्छायः अपि वर्तते। किन्तु दोषः वर्तते यत् अस्य जलं पेयं नास्ति क्षारं वर्तते। तो विधात्रा विधिना यथा अयं समुद्रः गांभीर्य गुण संपन्नः रचितः रत्न वान विरचितः एवं च निर्मलच्छायः विरचितः तथा सरसपानीयः सरसं पानीयम् आस्वादनीयं पानीयं वर्तते यस्मिन् जलं यस्मिन् तादृशः अयं कथं न निर्मितः इति पद्यस्य गाथायाः वा अर्थः वर्तते। अत्र अलङ्काराणां सन्देहः प्रतीयते। अत्र प्रस्तुतः यदि मन्यते समुद्रस्य वर्णनम् अस्ति तो प्रस्तुते समुद्रे सति अत्र जलनिधिः यः विशेष्य शब्दः वर्तते विशेष्य बोधकः शब्दः स एकार्थकः एव वर्तते। किन्तु तस्य विशेषणं यदस्ति गभीरः रत्ननिर्भरः निर्मलच्छायः इति श्लिष्टः अस्ति श्लिष्टं वर्तते द्व्यर्थकं वर्तते। कस्मिंश्चित् पुरुषे अपि एतद् विशेषणं संगच्छते यः महान् पुरुषः वर्तते गांभीर्य गुणः तत्र अस्ति स धनवान् अस्ति रत्नानाम् आकरः वर्तते एवं निर्मलकान्तिः सौन्दर्यवान् अपि अस्ति सुन्दरः अपि अस्ति। तो तादृशस्य पुरुषस्य प्रतीति भवति यः एतादृग्गुण संपन्नः अस्ति किन्तु तस्य धनं यत् वर्तते तद्धनं केनापि भोक्तुं न शक्यते तत्रत्या समृद्धिः आस्वादनीया नास्ति भोग्या नास्ति स कृपणः वर्तते अथवा अन्यायेन स धनम् उपार्जितवान् नतः धार्मिकेन केनचित् अन्यायोपार्जितस्य तस्य वित्तस्य ग्रहणं भोगः वा कर्तुं न शक्यते। तो एवं यदि एता कल्पना क्रियते समुद्रः एव कविना वर्णयितुं विवक्षितः तो समुद्रः एव प्रस्तुतः वर्तते किन्तु तस्य विशेषणस्य साम्यात् अत्र अप्रस्तुतस्य कस्यचित् अर्थस्य महापुरुषरूपस्य महाधनिकस्य कृपणस्य अथवा अन्यायोपार्जित वित्तस्य प्रतीति भवति। तर्हि अत्र समासोक्तिः अलङ्कारः स्वीकर्तुं शक्यते। यत् प्रस्तुतात् अप्रस्तुतस्य प्रतीतिः यत्र भवति तत्र समासोक्तिः इति पूर्वं प्रतिपादितम्। समान विशेषण माहात्म्येन प्रस्तुते अप्रस्तुतस्य व्यवहारः यत्र प्रतीयते
तत्र समासोक्ति भवति। अतः संदेहः भवति कि अत्र समुद्रे प्रस्तुते विशेषण साम्यात् अप्रस्तुतार्थस्य प्रतीतेः किम असौ समासोक्तिः वर्तते, अथवा एवं यदि कल्प्यते यत् अत्र समुद्रः वर्तते अप्रस्तुतः, अप्रस्तुतात् समुद्रात् प्रस्तुतस्य कस्यचित् तादृशस्य पुरुषस्य प्रतीति भवति, तदा तु अप्रस्तुत प्रशंसालंकारः वा वर्तते इति संदेहः अत्र भवति। किम अब्धेः समुद्रस्य प्रस्तुतस्य मुखेन कस्यापि तत्समगुणतया प्रस्तुतस्य प्रतीतेः इयम् अप्रस्तुत प्रशंसा वा वर्तते इति संदेहः। यत्र प्रस्तुतात् अप्रस्तुतस्य व्यवहारः समान विशेषण बलात् प्रतीयते तत्र समासोक्तिः, किंतु अप्रस्तुतात् यदि प्रस्तुतस्य प्रतीतिः भवति तदा भवति अप्रस्तुत प्रशंसालंकारः। तो कः अलंकारः यत्र स्वीकरणीयः इति निश्चयः यत्र न भवति। एवं संशय विषयता अत्र उभयोः अलंकारयोः समासोक्त्य प्रस्तुत प्रशंसालंकारयोः समान रूपेण वर्तते। संदेह विषयत्वम् एव अत्र चमत्कृति गोचरं भवति। अपरम अपि उदाहरणं दत्तं नयनानन्ददायिन्दोः बिम्बमेतत् प्रसीदति। नयनानन्ददायी नयनानन्दजनकम् इंदोः बिम्बम् अथवा नयनानन्ददायी यः वर्तते इंदुः तस्य एतत् बिम्बं प्रसन्नम् अस्ति और अधुनापि निरुद्धासम् अविशीर्णमिदं तमः, किंतु तमः इदानीम् अविशीर्णम् अस्ति, नष्टं नास्ति। यत्तमः सर्वाः आशाः दिशः रुद्धवत् रुरोध। अत्र उच्यते, अत्र वर्णितम् अस्ति नयनानन्ददायी यः इंदुः वर्तते चंद्रः तस्य बिम्बं प्रसीदति पूर्व दिशायाम् उदेति, किंतु अधुनापि तमः नष्टं नास्ति। निरुद्धाः आशाः दिशः येन तत्तमः न विशीर्णम्। अत्र उच्यते किम कामस्य उद्दीपकः अयं कालः वर्तते इति अर्थः अत्र प्रकारान्तरेण कविना प्रतिपादितः। अतः पर्यायोक्तालंकारः वर्तते। कस्यचित् अर्थस्य भंग्यन्तरेण प्रकारान्तरेण प्रतिपादनं पर्यायोक्तालंकारः भवति इति पूर्वं प्रतिपादितं। तो अत्र किं कामस्य उद्दीपकः कालः वर्तते इति भंग्यन्तरेण अभिधानात् पर्यायोक्तं वर्तते उत अथवा। अत्र इंदुबिम्बं यदस्ति तत् इंदुबिम्ब इति पदं कस्याश्चित् नायिकायाः मुखस्य कृते यदि प्रयुक्तं तर्हि इंदुबिम्बं
इति विषयीवाचकस्यैव शब्दस्य प्रयोगः वर्तते। विषयस्य अत्र मुखस्य निगरणम् अस्ति। यदि इंदुबिंब शब्देन साध्यवसानया लक्षणया कस्याश्चित् मुखम उच्यते तदा एतादृशस्थले अतिशयोक्तिः अलङ्कारः भवति। तर्हि किम् अतिशयोक्तिः अस्ति? वदनस्य इंदुबिंबतया अध्यवसानात् अतिशयोक्तिः वर्तते। अथवा अस्मिन् पद्ये बिंबम एतत् प्रसीदति, एतत् पदम् अपि प्रयुक्तम्। अतः एतत् इति पदेन यदि मुखम निर्दिश्यते, इंदुबिंब शब्देन चंद्रबिंबम निर्दिश्यते उपमानम्, एतत् शब्देन मुखम, तर्हि इंदुबिंबा भिन्नम एतत् मुखम प्रसीदति इति अर्थः भवति। तदा रूपकम् अपि वर्तते वा? तो एतदिति वक्त्रं निर्दिश्य तद्रूपा रूपवशात् रूपकं वर्तते। अथवा अत्र द्वयोः समुच्चयः वर्तते, प्रसीदति। प्रसादन क्रिया यां मुखस्यापि अन्वयः वर्तते, एवं च इंदुबिंबस्यापि अन्वयः वर्तते। अतः तयोः समुच्चय विवक्षायां दीपकं वर्तते। अथवा दीपके किं भवति? एकं प्रस्तुतं भवति, एकं अप्रस्तुतं भवति। प्रस्तुता प्रस्तुतयोः एक धर्मस्य तत्र अन्वयः भवति। तो यदि एवं कल्पना क्रियते, एतत् शब्देन बोध्यमानं मुखं प्रस्तुतं वर्तते, इंदुबिंबम अप्रस्तुतम् अस्ति, तर्हि प्रस्तुता प्रस्तुतयोः प्रसादन क्रियया प्रसीदति इति पदवाच्यया क्रियया संबंधात् दीपकालंकारः वर्तते। प्रस्तुता प्रस्तुतयोः एक धर्माभि संबंधः दीपकं भवति। अथवा तुल्ययोगिता स्वीक्रियताम्, तुल्ययोगितायां केवलयोः प्रस्तुतयोः एव, केवलयोः अप्रस्तुतयोः एव एक धर्माभि संबंधः भवति। तो यदि एवं कल्पना क्रियते कि भवनस्य उपरि कस्याश्चित् नायिकायाः मुखम् अपि प्रसीदति, प्रकाशते, पूर्वस्यां दिशि चन्द्रः अपि प्रकाशते, तर्हि उभयोः वर्णनं यदि कविना अभिप्रेतं वर्तते, तर्हि उभयोः प्रकृतत्वात् प्रकृतयोः प्रसादन क्रियया धर्मेण संबंधात् तुल्य योगिता किं वर्तते। अथवा प्रदोष समये विशेषण साम्यदानात् आननस्य अवगतिः भवति। प्रदोष कालस्य वर्णनं यदि स्वीक्रियते, तर्हि विशेषणं तादृशं दत्तं वर्तते येन मुखस्यापि अवगतिः भवति, तर्हि समासोक्तिः अपि भवति। अथवा मुख नैर्मल्यस्य प्रसंगः वर्तते, कस्याश्चित् मुखस्य निर्मलतायाः वर्णनं प्रस्तुतं वर्तते, किन्तु चन्द्रस्य निर्मलतायाः वर्णनं यत्र क्रियते, तर्हि अप्रस्तुतस्य चन्द्र नैर्मल्य वर्णस्य सत्वात्, अर्थात अप्रस्तुतात् चन्द्र वर्णनात् प्रस्तुतस्य मुखस्य अवगतिः भवति। अतः अत्र अप्रस्तुत प्रशंसालंकारः वा स्यात् इति बहूनां संदेहात् अयमेव अलंकारः, अर्थात संदेह संकरः एव वर्तते, न तु कश्चित् एकः अलंकारः यत्र चमत्कृतिम् आधातुं क्षमः संदेहः एव चमत्कारकः वर्तते। किंतु यत्र
एकस्य अलङ्कारस्य साधकं प्रमाणं भवति, अपरस्य बाधकं प्रमाणं भवति, तदा तु तत्र संदेहः न भवति, एकस्य निर्णयः जायते। यथा केनचित् उक्तं सौभाग्यं वितनोति वक्त्रशशिनोः ज्योत्स्नेव हासद्युतिः। हासद्युतिः या वर्तते, हासरूपा द्युतिः प्रकाशः यः वर्तते, सः वक्त्रशशिनः सौन्दर्यं वर्धयति, वितनोति, विस्तारयति। अत्र वक्त्रशशिनोः अत्र कः समासः आश्रयणीयः? यदि वक्त्रं शशि इव इति उपमित समासः स्वीकरणीयः, तर्हि शशि सदृशस्य वक्त्रस्य हासद्युतिः इति बोधः भवति। तो वक्त्रं विशेष्यतया यत्र भाति, अतः तत्र हासस्य अन्वयः मुख्य रूपेण वक्त्रे एव संभवति, न तु चंद्रे। तो हासद्युतिः इति उपमायाः साधकं प्रमाणं वर्तते, न्यायः वर्तते। यतो हि हासस्य संबंधः मुख्य रूपेण मुखे नैव संभवति, मुखे एव हासः भवति, चंद्रे हासः न भवति। तत्र तु हास सादृश्यात् नैर्मल्यं वक्तुं शक्यते, किंतु हासस्य, हास पदार्थस्य, हास शब्दवाच्यस्य अर्थस्य अन्वयः वक्त्रे एव संभवति। अतः शशि सदृशस्य वक्त्रस्य हासद्युतिः इति बोधः भवति। अतः यत्र साधकं प्रमाणम् आयातम् उपमायाः साधकं प्रमाणं साधकं वर्तते हासद्युतेः कथनम्। तर्हि अत्र वक्त्रशशिनोः इत्यत्र मयूरव्यंजकादि समासः यदि क्रियते तर्हि वक्त्रम् एव शशि, वक्त्ररूपं शशि। तो शशि पदार्थः उत्कटतया प्रतीयते, तर्हि तत्र रूपके शशिनः बोधः विशेष्यतया प्रतीयते। अतः संदेहः न कर्तुं शक्यते यत् एतादृशस्थले उपमित समासः करणीयः, तर्हि उपमा स्वीकरणीया, अथवा मयूरव्यंजकादि समासः मन्तव्यः, तदा रूपकं स्वीकरणीयम् इति संदेहः यत्र नास्ति। यतो हि हासद्युतेः अन्वयः वक्त्रे एव संभवति, यतः उपमित समासे एव समासः स्वीकरणीयः, उपमा एव स्वीकरणीया। शशि सदृशे वक्त्रे एव हासद्युतेः समन्वयात् तदेव उच्यते इत्यत्र मुख्यतया अवगम्यमाना हासद्युतिः वक्त्रे एव आनुकूल्यं भजते इति उपमाया साधकं वर्तते। शशिना तु न तथा इति हासद्युतिः प्रतिकूला वर्तते इति रूपकं प्रति तस्याः हासद्युतेः बाधकः वर्तते। एवमेव वक्त्रेन्दौ तव सत्ययं यदपरः शीतांशुरुज्जिम्भते इत्यत्र वक्त्रेन्दौ इत्यत्र वक्त्रम एव इंदुः अथवा इंदु सदृशं वक्त्रम इति अत्रापि संदेहः भवति, कः अलङ्कारः स्वीकरणीयः। किन्तु अत्र रूपकस्य साधकता वर्तते अपरः शीतांशुः इति उक्तम्। तो अपर शीतांशुत्वम् अपर चंद्रत्वम् इंदौ एव संभवति न तु वक्त्रे। अतः अपर चंद्रत्वम् अत्र रूपकस्य साधकं वर्तते, उपमाया बाधकं वर्तते। एवमेव राजनारायणं लक्ष्मीः त्वामालिङ्गति निर्भरम्। अत्र लक्ष्मीः राजनारायणम् आलिङ्गति,
तर्हि लक्ष्मी नारायण सदृशं राजानं परपुरुषम् आलिंगितुं न शक्नोति, अतः उपमित समासः यत्र न स्वीकरणीयः। यतो हि अत्र लक्ष्मी कर्तृकं यत् आलिंगनं वर्तते तस्य कर्मता नारायणे एव संभवति। राजरूपे नारायणे नारायणत्वेन ज्ञाते राजने संभवति, न तु नारायण सदृशे अन्यत्र राजनी। एवं लक्ष्मी कर्तृकम् आलिंगनम् अत्र उपमायाः वर्तते बाधकं रूपकस्य साधकम्। एवमेव पादाम्बुजं भवतु नो विजयाय मंजीर सिंजित मनोहर मंबिकायाः इत्यत्र पादाम्बुजम् इत्यत्रापि संदेहः भवति यत् पादः अम्बुजम् इव, अम्बुज सदृशः पादः अथवा पादः एव अम्बुजः। तर्हि यत्र मंजीर सिंजित मनोहरम, मंजुनः मंजीरस्य नूपुरस्य सिंजितेन शब्देन मनोहरम इति विशेषणं दत्तं। तर्हि नूपुर मनोहरत्वं पादे एव संभवति, न तु अम्बुजे। अतः अम्बुज सदृशः नूपुर सिंजित मनोहरः पादः विजयाय भवतु इति उपमायाः साधकत्वम् अत्र वर्तते। मंजीर सिंजित मनोहरत्व रूपे विशेषणे उपमायाः साधकत्वं रूपकस्य च बाधकत्वं वर्तते। अतएव उक्तं वर्तते पूर्वं कि न्यायस्य एवं च साधक प्रमाणस्य बाधक प्रमाणस्य च यत्र अवतारः भवति तत्र तु एकस्य अलङ्कारस्य निर्णयः जायते, अतः तत्र संदेह संकरः न भवति। किन्तु यत्र न एकस्य अलङ्कारस्य साधकः अथवा बाधकः अवतरति तत्र एव संदेह संकरः भवति। एवं द्वितीयः संकरस्य भेदः वर्तते संदेह संकरः। तृतीयः संकरः वर्तते तत्र उक्तं स्फुटमेकत्र विषये शब्दार्थालंकृति द्वयं व्यवस्थितं च अभिन्ने एव पदे स्फुटतया यत् उभौ अपि शब्दार्थालंकारो व्यवस्थां समासादयतः सः अपि अपरः संकरः वर्तते। एकस्मिन्नेव पदे यत्र द्वौ शब्दार्थालंकारो प्रविष्टौ भवतः ते एकाश्रय संकरस्य उदाहरणं दीयते। स्पष्टोल्लसत् किरणके सरसूर्यबिम्ब विस्तीर्ण कर्णिकमथो दिवसारविन्दम् श्लिष्टाष्ट दिक् दल कलाप मुखावतार बद्धांधकार मधुपावली संचुकोच। अत्र रत्नाकर कवि कृते हरविजय नाम के काव्ये एकोनविंशे सर्गे संध्या वर्णनम वर्तते। अत्र उक्तं वर्तते अथ अनन्तरं दिवस रूपम अरविंदम। दिवसः जः वर्तते स अरविंदम अस्ति
अर्थात दिन रूपम यत् कमलम वर्तते तत्संचुकोच तत्संकुचितम जातम दिवसार बिंदम अथ संचुकोच। तो दिवस रूपे अरविंदे कमले कमले भवति कर्णिका भवति बीजकोशः भवति तर्हि एवं च केसरः केसराः भवन्ति। तर्हि अत्र उच्यते दिवस रूपे अरविंदे सूर्यस्य किरणाः ये सन्ति ते एव केसराः सन्ति। एवं सूर्यबिंबं यत् वर्तते तत् सूर्यबिंबम् एव कर्णिका अस्ति बीजकोशः वर्तते अस्य दिवसारविन्दस्य। एवं 10 दिशः याः सन्ति तो 10 दिशः याः सन्ति ताः दिशः एव अस्य दिवस रूपस्य कमलस्य 10 दलानि सन्ति। एवं दिवसारविन्दं संकुचितं जातं कमलं यदा संकुचितं भवति तदा कदाचित् तस्य उदरे भ्रमरः अपि बद्धः भवति। तो अंधकारः यः वर्तते स वर्तते भ्रमरः। तो भ्रमर मधु अंधकार भ्रमरः तत्रैव बद्धः जातः। एवं अत्र वर्णितम् अस्ति दिवसः अरविन्दं वर्तते किरणाः केसराः सन्ति सूर्यबिंबं बीजकोशः कर्णिका वर्तते 10 दिशः 10 दिङ्मुखानि दलानि सन्ति कमलस्य दिवसारविन्दस्य और तत्र आगतः अंधकारः मधुपावली वर्तते। एवं अत्र रूपकालंकारः अस्ति दिवसे अरविन्दस्य आरोपः किरणेषु केसरस्य आरोपः सूर्यबिंबे विस्तीर्णकर्णिकायाः आरोपः श्लिष्ट अष्टदिग् दलकलाप मुखे श्लिष्ट अष्ट दिक्षु श्लिष्टाष्ट दिक्षु दलकलापस्य आरोपः अत्र कृतः अंधकारे मधुपस्य आरोपः कृतः अतः अत्र वर्तते रूपकालंकारः। एवमेव स्पष्टोल्लसत् किरण केसर सूर्य बिंब विस्तीर्ण कर्णिकम् एतावत् यावत् अत्र अनुप्रासः अपि वर्तते उल्लसत् किरण केसर अत्र अनुप्रासः अपि वर्तते एकं पदम् एवं जातं स्पष्टोल्लसत् किरण केसर सूर्य बिंब विस्तीर्ण कर्णिकम् अत्र रूपकम् अपि वर्तते एवं च अत्रैव अनुप्रासः अपि वर्तते। तो स्पष्टतया एकस्मिन् आश्रये एकस्मिन् समस्त रूपे पदे शब्दार्थालंकारयोः अनुप्रास रूपकयोः अत्र स्थितिः वर्तते। तो अलंकारो स्फुटतया प्रतीयेते तस्फुटमेकत्र विषये शब्दार्थालंकृति द्वयं व्यवस्थितं भवति। एवं शंकरः यः वर्तते स त्रिधा वर्तते अंगांगी भाव रूपः शंकरः एवं संदेह शंकरः एवं च एकाश्रय शंकरः यस्मिन् यत्र एकस्मिन्नेव पदे शब्दालंकारः अर्थालंकारश्च प्रविष्टः भवति तेनासौ त्रिरूपः परिकीर्तितः तस्मात् कारणात् त्रिरूपः अयं शंकरः वर्तते। एवं काव्य प्रकाशे पूर्वं
अनेके अर्थालंकाराः विचारिताः तेषां संसृष्टिः शङ्करश्च अन्ते प्रदर्शितः अन्तिमः अद्य शङ्करालङ्कारः निरूपितः एवं अनेन प्रकारेण अयं व्याख्यानक्रमः पूर्णताम् एति। ओम हरि ओम तत्सत्।